राष्ट्रपतेः रामनाथ कोविन्दस्य महाराष्ट्रयात्रायाः अद्य तृतीयं दिनमस्ति। राष्ट्रपतिः अद्य मुम्बईस्थ भारतीय वायुसैन्यबलस्य 22तमाय वेसल स्क्वाड्रन् पोत प्रक्षेप्यास्त्र एककाय राष्ट्रपतिध्वजं समर्पयिष्यति। सहैव प्रैष विभागात् स्मारकचिटिकाम् अपि प्रख्यापयिष्यति। संसदः शीतकालिके सत्रे लोकसभायाम् अद्य एतच्छताब्दीकम् उच्च न्यायालयस्य उच्चतम न्यायालयस्य च न्यायाधीशानां वेतन सेवा संबद्ध संशोधन विधेयकम् आलक्ष्य चर्चा। सीवीसी इत्येतत् दिल्ल्यारक्षिबल संबद्धं च द्वे अन्ये विधेयके अपि विचाराय अभ्युपगमनाय च प्रस्तोष्यन्ते। राष्ट्रीय राजधानी क्षेत्रे दिल्ल्यां वायुः गुणवत्तायां परिष्कारदिशि विभिन्न क्षेत्रेषु कृतोपायानन्तरमपि वायुगुणवत्ता अतीव चिन्तावहा भूय गभीर श्रेण्याम् एव वर्तते। राष्ट्रीय राजधानी क्षेत्रे स्वच्छेन्धन रहितान् उद्योगान् पिधातुम् आदेशः। उल्लङ्घनकर्तृणः काठोर्येन दण्डयिष्यन्ते। भारतेन ओडिशायाः चान्दीपुरत एकीकृत परीक्षण संबद्धस्य धरातलात् गगनं प्रति लक्ष्यभेदकपरस्य प्रक्षेप्यास्त्रस्य सफल परीक्षणं कृतं। रक्षामन्त्रिणा राजनाथसिंहेन भारतीय रक्षानुसन्धान परिषदे भारतीय नौसैन्यबलाय उद्योग जगते च वर्धापनानि प्रदत्तानि। प्रोक्तं भारतीय वायुसैन्यबलस्य क्षमतायां वृद्धिः। अमेरिकीयः राष्ट्रपति जो बाइडेन रूसदेशीय राष्ट्रपतिं सञ्चेतयत्। प्रोक्तं रूसदेशः यूक्रेनं प्रति आक्रमणं करोति चेत् पश्चिमे जगत् रूसदेशे सन्धारयिष्यति काठोर्येन आर्थिकप्रतिबन्धाः। अपरतः पुतिन अवदत् नाटो सैन्यसङ्घटनं पूर्वं प्रति विस्तारम् अपाकरिष्यति इति सुनिश्चयो भवेत्। अपि च क्रीडावार्तायाम् ऑस्ट्रेलिया इंग्लैंडयोर् मध्ये ब्रिस्बेन क्रीडाङ्गणे ऐषमः एशेस् इत्याख्या क्रिकेट निकष स्पर्धा श्रृंखला समारब्धा। इंग्लैंड प्रथमं क्रीडयति। साम्प्रतं यावत् आरम्भिकाः 4 क्रीडकाः बहिर्भूताः। अथ च चैंपियंस लीग पादक कन्दुक प्रतियोगितायां लिवरपूल दलम् एसी मिलान इत्येतत् दलं पराजित्य समूहे सर्वाः स्पर्धाः विजेतृगणस्य प्रथमः आङ्ग्लसङ्घः सञ्जातः। अभिवादये, अहमस्मि ऋचा। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। राष्ट्रपतेः रामनाथ कोविन्दस्य महाराष्ट्र यात्रायाः अद्य तृतीयं दिनमस्ति। राष्ट्रपतिः अद्य मुम्बईस्थ भारतीय वायुसैन्यबलस्य 22तमाय वेसल स्क्वाड्रन् पोत प्रक्षेप्यास्त्र एककाय राष्ट्रपतिध्वजं समर्पयिष्यति। सहैव प्रैष विभागात् स्मारकचिटिकाम् अपि प्रख्यापयिष्यति। राष्ट्रपतिः रामनाथ कोविन्दः स्वीय महाराष्ट्र यात्रायाः द्वितीये दिवसे पुणे नगरस्य लोहगांव इत्यत्र स्थितस्य वायुसैन्यस्थानकस्य यात्रां समपादयत्। वायुसैन्यस्थानके राष्ट्रपतिः रामनाथ कोविन्दः वैमानिकोड्डयन प्रदर्शनीं दृष्टवान् तथा च सैनिकैः समं संवादमपि कृतवान्। संसदः शीतकालिके सत्रे लोकसभायाम् अद्य एतच्छताब्दीकम् उच्च न्यायालयस्य उच्चतम न्यायालयस्य च न्यायाधीशानां वेतन सेवा संबद्ध संशोधन विधेयकम् आलक्ष्य चर्चा। सीवीसी इत्येतत् दिल्ल्यारक्षिबल संबद्धं च द्वे अन्ये विधेयके अपि विचाराय अभ्युपगमनाय च प्रस्तोष्यन्ते। अपरतः राज्यसभायाम् अद्य स्वास्थ्य मंत्री डॉक्टर मनसुखः मांडवियाः एतत् शताब्दीकं सहायता प्राप्त जननीय प्रौद्योगिकं विनिमयं विधेयकम् अभ्युपगन्तुं प्रस्तोष्यति। सममेव 20-20 सरोगेसी विनिमयनं विधेयकमपि अभ्युपगन्तुं प्रस्तोष्यति।
राष्ट्रीय राजधानी क्षेत्रे दिल्ल्यां वायोः गुणवत्तायां परिष्कार दिशि विभिन्न क्षेत्रेषु कृतोपायानन्तरमपि वायुगुणवत्ता अतीव चिन्तावहा भूय गभीरश्रेण्याम् एव वर्तते। क्षेत्रस्य चिन्ताकुलां वायुगुणवत्तां निध्याय वायुगुणवत्ता आयोगेन वातेः आधारभूत संरचनायाः आपूर्तेः च उपलब्धतायाः अनन्तरमपि औद्योगिक क्षेत्रेषु स्वच्छेन्दनरहिताः राष्ट्रीय राजधानी क्षेत्रीयाः उद्योगाः पिनद्धाः सन्ति। उल्लङ्घनकर्तृभ्यः औद्योगिक एककेभ्यः अस्य मासस्य 12 दिनं यावत् सञ्चालनाय अनुमतिः नैव भविष्यति। भारतं धरातलात् गगनं प्रति क्षमतायुतस्य प्रक्षेप्यास्त्रस्य सफलं परीक्षणं कृतवत्। भारतीय रक्षानुसंधान परिषदा विनिर्मितस्य अस्य अल्पदूरीतः गगनं प्रति लक्ष्यभेदकस्य लम्बवत् प्रक्षेप्यास्त्रस्य अस्य परीक्षणं मंगलवासरे ओडिशायाः चान्दीपुरतः समनुष्ठितम्। अवधेयास्पदमस्ति यत् धरातलात् गगने लक्ष्यभेदपरम् अल्पसमयात्मकं प्रक्षेप्यास्त्रमिदं सन्धत्ते। VLSRSAM इति प्रक्षेप्यास्त्रं 15 किलोमीटर दूरादेव स्वीय लक्ष्यं भेत्तुम् अस्ति सक्षमम्। भारतीय रक्षानुसंधान परिषदा भारतीय नौसैन्यबलाय इदं VLSRSAM इति प्रक्षेप्यास्त्रं निर्मितमस्ति। इदं प्रक्षेप्यास्त्रं भारतीय नौसैन्यबलस्य युद्धपोतेषु संस्थापयिष्यते, येन हि नौसैन्यबलस्य शक्तिः विवर्धयिष्यते। प्रधानमंत्री नरेंद्र मोदी ह्यः उत्तरप्रदेशस्य गोरखपुरे 90 कोटिरूप्यकाधिकाः विकासपरियोजनाः राष्ट्राय समर्पिताः। प्रधानमंत्री मोदी एकस्य उर्वरक संयंत्रस्य तथा च गोरखपुरस्थ अखिल भारतीयायुर्विज्ञान संस्थानस्य पूर्णरूपेण कार्यात्मक परिसरस्य भारतीय चिकित्सानुसंधान परिषदः केन्द्रस्य नूतन भवनस्य उद्घाटनं कृतवान्। अवधेयास्पदमस्ति यत् गोरखपुर उर्वरक संयंत्रम् उर्वरकोत्पादने आत्मनिर्भरतां सम्पादयितुं साहाय्यं करिष्यति। प्रधानमंत्री नरेंद्र मोदी उर्वरकस्य नैयून्यं समापयितुं स्वीय प्रशासनस्य त्रिस्तरीय कार्ययोजनायाः उल्लेखं कृतवान्। अस्याः योजनान्तर्गतं गोरखपुरस्थ संयंत्रं पुनर्जीवितं जातम्। प्रधानमंत्री मोदी अचकथत् यत् न केवलं उर्वरक संयंत्र परियोजना पुनरुज्जीविता अपितु संयंत्राय निरन्तरोर्जापूर्तिं सुनिश्चेतुं प्रधानमंत्री ऊर्जा गंगा योजनया सह अपि योजितम्। प्रधानमंत्री नरेंद्र मोदी गोरखपुरस्थ अखिल भारतीयायुर्विज्ञान संस्थानं भारतीय चिकित्सानुसंधान परिषद क्षेत्राय राज्याय च वरदानरूपं प्रत्यपादयत्। प्रधानमंत्री उक्तवान् यत् गोरखपुरे भारतीय चिकित्सानुसंधान परिषदः शोधकेन्द्रस्य निर्माणेन अधुना इन्सेफेलाइटिस् इति रोगादपि विमुक्त्यभियानमपि सशक्ती भविष्यति। ह्यः भारतीय जनता पार्टी इति दलस्य संसदीय दलस्य उपवेशनं समनुष्ठितम्। प्रधानमन्त्रिणं मोदिनं समेत्य एतद्दलीयाः वरिष्ठनेतारः उपवेशने अस्मिन् सहभागम् अकुर्वन्। उपवेशने प्रधानमन्त्रिणा मोदिना संसत् सदस्येभ्यः नैके महत्वपूर्णाः परामर्शाः प्रदत्ताः। तथा च खेल स्पर्धा माध्यमैः स्वीये स्वीय क्षेत्रे अत्यधिकं संपर्कं विधातुं प्रार्थयत् प्रधानमंत्री मोदी। भाजपा संसदीय दलीयोपवेशने केंद्रीय मंत्री प्रहलाद जोशी प्रत्यपादयत् यत् प्रधानमंत्री सांसदान् खेल स्पर्धा, शारीरिक स्पर्धा, सूर्य नमस्कारादि स्पर्धा चेति आयोजयितुं प्रार्थितम्। सममेव ये पद्म पुरस्कारेण पुरस्कृताः तैः सह साक्षात् कार्यक्रमम् अपि विधातुम् आह्वानं कृतम्। विज्ञान प्रसारः गुरुकुल कांगड़ी विश्वविद्यालयः हरिद्वारम् इत्यनयोर मध्ये संस्कृत भाषायां विज्ञानं संचारं लोकप्रियं कर्तुं तत् विस्ताराय च स्कोप इन संस्कृत इत्युद्देश्येन एकम् अभिसन्धि ज्ञापनं विगते 6 दिनाङ्के सञ्जातम्। अनेन नवपदक्षेपेण प्राचीनतमां संस्कृत भाषां लोकप्रियं विज्ञान साहित्ययोः निर्माणे तथा च विज्ञान संचार गतिविधयः विवर्धयितुम् अवसरो भविष्यति इति।
अमेरिकीयः राष्ट्रपतिः जो बाइडेन रूसदेशीय राष्ट्रपतिं सञ्चेतयत्। प्रोक्तं रूसदेशः यूक्रेनं प्रति आक्रमणं करोति चेत् पश्चिमी जगत् रूसदेशे सन्धारयिष्यति काठोर्येन आर्थिकप्रतिबन्धाः। अपरतः पुतिन अवदत् नाटो सैन्यसङ्घटनं पूर्वं प्रति विस्तारम् अपाकरिष्यति इति सुनिश्चितो भवेत्। ऑस्ट्रेलिया इंग्लैंडयोर्मध्ये ब्रिस्बेन क्रीडाङ्गणे ऐषमः एशेज इत्याख्या क्रिकेट निकष स्पर्धा श्रृंखला समारब्धा। इंग्लैंड प्रथमं क्रीडयति। साम्प्रतं यावत् 50 धावनाङ्कान् समर्ज्य इंग्लैंड दलाय स्वीय आरम्भिक 4 क्रीडकानां हानिः जाता। चैंपियंस लीग पादकन्दुक प्रतियोगितायां लिवरपूल दलम् एसी मिलान इत्येतत् दलं पराजित्य समूहे सर्वाः स्पर्धाः विजेतृगणस्य प्रथमः आङ्ग्ल संघः सञ्जातः। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।